समर्पयामि गन्धं गन्धद्वारान्दुरादर्शां नित्यपुष्टाङ्करेषिणीं ईश्वरेवं सर्वभूतानां तामियोपमये श्रियं गन्धं समर्पयामि नमः दिव्यपरिमलचन्द्रां समर्पयामि मनसः कामवाक्कूटिं वाचः सत्यमसीमहि वसुरागमरूपमनसमय श्रेयतां यशः आभरणार्थम् अक्षतां समर्पयामि अक्षद्लवेण्डि कर्दमेन प्रजाभूतामयि शम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं वसुपुवेन्दम हरिद्रां समर्पयामि कुङ्कुमां समर्पयामि नाना आवरणार्थं पुष्पाक्षते कुङ्कुमे पूजयामि ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः अंटू आ कुङ्कुमना कुङ्कुमना ओम ऐं ह्रीं श्रीं ऐं क्लीं सौः ओम नमः त्रिपुरसुन्दर्यै नमः श्रीं हृदयदेव्यै नमः श्रीं शिरोदेव्यै नमः श्रीं शिखादेव्यै नमः श्रीं कवचदेव्यै नमः श्रीं नेत्रदेव्यै नमः श्रीं हस्तदेव्यै नमः श्रीं कामेश्वर्यै नमः श्रीं भगवान्यै नमः श्रीं नित्यग्लन्यै नमः श्रीं वैरुण्यै नमः श्रीं वह्निवासिन्यै नमः श्रीं महाभद्रेश्वर्यै नमः श्रीं शबदोत्यै नमः श्रीं वरदे नमः श्रीं कुलसुन्दर्यै नमः श्रीं नित्यै नमः श्रीं नीलपताकै नमः श्रीं विजयै नमः श्रीं सर्वमङ्गले नमः श्रीं ज्वालामालिन्यै नमः श्रीं चित्रे नमः श्रीं महानित्यै नमः श्रीं परमेश्वर्यै नमः श्रीं मित्रे समये नमः श्रीं षष्ठी समये नमः श्रीं बुद्धे समये नमः श्रीं चिर्यानादमये नमः श्रीं लोमामुद्रमये